श्रीहरिः श्रीविष्णुसहस्रनामस्तोत्रम् शान्ताकारं भुजशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ओं श्री परमात्मने नमः। अथ श्रीविष्णुसहस्रनामस्तोत्रम्। ओं विश्वं विष्णुष्टकारो भूतभव्यो भवत्प्रभुः भूतकृद्भूतरुद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी चतुर्घ्नोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहोपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वः शिवः स्थाणुर्भूतादिनिधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्तुष्टस्थाविष्टः स्थावरो ध्रुवः अग्राह्यः शच्युतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूता त्रिकुब्धामा पवित्रं मङ्गलं परम् ईशानः प्रणदः प्रणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो मधो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतघ्नः कुतरात्मवान् सुरेशः शरणं शर्म श्रुताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकप्रमे आत्मा सर्वयोगविनिश्रुतः वसुसुमनाः सत्यः समात्मा संवितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा रसाकृतिः रुद्रो भौशिरा बभ्रविश्वनिः शुश्रावः अमृतः शाश्वतः ताणुरारोहो महातपः सर्वगः सर्वोद्भानुविश्वक्सेनो जनार्दनः वेदो वेदविद्व्यांगो वेदांगो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्युश्चतुरष्टचतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विषयोनिः पुरोसुः उपेन्द्रो वामनः परांशुर्मोघः चुचुरोजितः अतीन्द्रः संग्रह सर्गोधुतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशोपः श्रीमान्मयात्मा महादृध्रुः महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दां पतिः मरीचिर्दमनो हंसः सुपर्णो भुजवत्तमः हिरण्यनाभः तपः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमा स्थिरः अजो दुर्मषणः शास्ता विश्रुतात्मा सुरार्यः गुरुर्गुरोत्तमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषः त्रग्वी वाचस्पितृदार्धीः अग्रणिर्ब्राह्मणीः श्रीमन्यायो नेतः समीरणः सहस्रमूर्ध्रा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा सवृतः सम्प्रमर्दनः अहः संवर्तको वही नरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृगुषु भुगुभुः सत्कर्ता चतुर्थः साधुजनारणुरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टप्रचुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः पुरुषाहि ऋषभो विष्णुषपर्वा ऋषोदरः वर्धनोर्धमानश्च वियुक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो सुदोसुः नैकरूपो बृहद्रूपः चपिष्टः प्रकाशनः ओजस्तेजो धृतिधरः प्रकाशात्मा प्रतापनः वृद्धः स्पष्टाक्षरो मंत्रचन्द्रांशुर्भास्कराधितिः अमृतांशोद्भवो भानुः शाबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजितरन्तचेत् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकुत्कार्ता शुभौर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानजः अपां निद्राधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्योर्दो वायुवाहनः वासुदेवो बृहद्भानुरातिदेवः पुरन्दरः अशोकस्तरणस्तारः शूरः शौरिर्जनेश्वरः
अनुकूलः चितावर्तः पद्मी पद्मिनभेक्षणः पद्मनाभो रविन्दाक्षः पद्मगर्भः शरीरभृत् महर्षिर्धोर्धात्मा महक्षगरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवास्तमितिञ्जयः विक्षरोहितो मार्गो हेतुर्दामोदरः सह महीधरो महाभागो वेगवान्मिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो स्थानः संस्थानः स्थानदो ध्रुवः परधीः परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नयोन्नयोन्नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्रणदः प्रणवः पृतुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वैर्धोक्षजः ऋतुः दर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो दक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः स्थाविष्टो भूर्धर्मयुपो महामुखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षमः समीहनः यज्ञैज्यो महेज्यश्च कतुः सत्रं सतां गतिः सर्वदर्शी मुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुहृतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्दारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुद्धर्मी सदसत्क्षरं क्षरम् अविज्ञाता सत्रांशुरुधाता कृतलक्षणः गभस्तिनेमिः तत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूत्भोक्ता कपीन्द्रो भूर्दक्षिणः सोमपोऽमृतपः सोमः पुरजित्पुरुषोत्तमः विनयो जयः सत्यसन्धोतशारिः तत्त्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरन्तात्मा महो दधिजोऽन्तकः अजो महार्हिः स्वाभायोजितमित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्म त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः शिशिणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदः स्वाङ्गोजितः कृष्णोरूढः सङ्कर्षणोच्युतः वर्णो वर्णो वृक्षः पुष्कराक्षो महामनाः भगवान् भगः नन्दीवनमाली हलायुधाः आदित्यो ज्योतिरादित्यः सैटुर्गसत्तमः सुधन्वा कण्डपरशुद्धारणो द्रोणप्रदः दिविस्पुक्सरो वाचस्पत्रयो निजः त्रैसामा सामगः सामा निर्वाणं भेषजं भेषक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तितः त्रट्टा कुमुदः कौलेशयः गोहितो गोपतिर्गोप्ता ऋषभाक्षो ऋषप्रियः अनिवर्ते निवृत्तात्मा संक्षेप्ता क्षेमकृच्छुवः श्रीवत्सोक्षाः श्रीवासः श्रीपतिः श्रीमतां वरः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमाल्लोकत्राश्रयः स्वक्षः स्वङ्गः चितानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा तत्कीर्तिच्छिन्न संशयः उदीर्णः सर्वचक्षुर्णीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मान् निशितः कुम्भो शुद्धात्मा शोधनः अनिरुद्धो प्रत्यतः प्रद्युम्नो मितविक्रमः कालनेमिनिः वीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देशो परविष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकुद्ब्रह्म ब्रह्म ब्रह्मवर्धनः ब्रह्माद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्म महातेजा महोर्गः महागतुर्महायज्वा महायज्ञो महाविः स्तव्यः तौप्रियः तोत्रं तुतिः तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तनामयः मनोजवस्तीर्थकरो सुरेता वसुप्रदः वसुप्रदो वासुदेवो असुरसुमना हविः सद्गतिः सत्रुतिः सत्ता सद्भूतिः तत्परायणः शूरसेनो दृश्रेष्ठः सन्निवासः स्वीयामनः भूतावासो वासुदेवः सर्वासुनिलयो नलः दर्पः दर्पदो दृप्तो दुधरो धापराजितः
विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकर्मूर्तिर्व्यक्तः शतमूर्तिः शताननः एकोनैकः सवः कः किम् एतत्पदमन्नुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तोत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गचन्दनाङ्गदी वीरः विषमः शून्यो वृथः शिरच्चलच्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधा धराधरः तेजो ऋषो धृतिधरः सर्वक्षत्रभृतांवरः प्रग्रहो निग्रहो व्याघ्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहु चतुर्योश्चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जो दुर्तिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंगः सुतंतुस्तंतुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुंदरः सुन्दररत्नाभः सुलोचनः अर्को वाजसनः शृंगे जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महाकर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृताशोऽमृतोपहो सर्वज्ञः सर्वतोमुखः सुलभः सुहृतः सिद्धः शत्रुजिच्छत्रुतापनः न्याग्रोध्वधूम्रो शठक्षुणुरान्ध्रणिशूदनः सहस्रार्चिः सप्ताजीवः सप्तैदः सप्तवाहनः अमूर्तिरणघोचिन्त्यो भयकृद्भयनाशनः अणुबृहत्कुशः स्थूलो गुणभिर्निर्गुणमहान् अधृतः सुधृतः स्वास्यः प्रग्वांशोऽंशोर्धनः भारवत्खातीतो योगी योगीशः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमहितादमः अपराजितः सर्वसाहो नियन्ता नियमो यमः सत्त्वात्मिकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हिः प्रियाकृतीतिवर्धनः विहासगतिर्ज्योतिः सुरुचिर्हृद्भुगुभुः रविर्विलोचनः सूर्यः सविता रविलोचनः अनंतो हृद्भोक्ता सुखदोनैकजोग्रजः अनिर्विण्णः सदामश्री लोकाधिष्ठानमद्भुतः सनासनाततमः कपिलः कपिलप्रियः स्वस्तिदः स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री विक्रम्योर्जितशासनः शब्दातिगः शब्दसहः शिशिरः चरुरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणां वरः विद्वत्तमो वितभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः अर्किणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीजितमन्युर्भयापहः चत्रस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीः सूरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पः सः प्रजागरः ऊर्ध्वगः सप्तत्थाचारः प्रणदः प्रणवः प्रणः प्रमाणं प्रणल्यः प्रणभृत्प्रणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिरज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृध्यग्निकृध्यग्नि यज्ञभुग्यज्ञसाधनः यज्ञान्तकृध्यग्निगुह्यमन्नमन्नादेव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकी नंदनः त्रष्टाकितीयः पापनाशनः शङ्खाभृन्नन्दकी चक्री शाङ्गधन्वगदाधरः रथाङ्गपणिरक्षोभ्यः सर्वप्रहणायुधः कृष्णार्पणमस्तु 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 कृष्णं वन्दे जगद्गुरुम्